आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करम् सर्वभक्तिष्ठिदं मुक्तिदं माधवं सत्यनारायणं विष्णुं भजे सर्वदा लोककल्याणपारायणं देवगो विप्ररक्षार्थसद्विग्रहम् दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं सत्यमीशं भजे दक्षिणे यस्य गंगा सुभासोवते राजते सारमायस्य वामे सदा प्रसन्नाननो भाति भव्यस्य तं सत्यनारायणं विष्णुमीशं भजे संकटे संकरे यं जनः सर्वदा स्वात्मभिनाशनाय स्मरे पीडितः पुण्यकृत्यो भवेद्यच्च यत्प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्त्याय भक्तप्रियः सर्वभूताश्रयं तं विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मण साधुवेशस्य तुङ्गध्वजो मध्ये भवन्ति श्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं